श्रीजानकीस्तुति। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा। दारिद्र्यरणसंहर्त्रीं भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसंहर्तीं भक्ताभीष्टां सरस्वतीं परिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरां वृद्धिम् अनघामरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरम् पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सदीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभाम्। जानकी त्वं नमस्यामि सर्वपापप्रणाशिनीं सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा। सीतां सर्वानवद्याङ्गीं भजामि सततं हृदा। इति जानकीस्तुति सम्पूर्णम्।